आयुरारोग्यभाग्यमुलकुरकु श्रीसूर्य अष्टोत्तरशतनामावली जपकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापग्नं प्रणतोऽस्मि दिवकरम् ॐ श्रीसूर्य अष्टोत्तरशतनामावली ॐ अरुणाय नमः ॐ शरण्याय नमः ॐ करुणारससिन्धवे नमः ॐ असमानबलाय नमः ॐ आत्तरक्षकाय नमः ॐ आदित्याय नमः ॐ आदिभूताय नमः ॐ वेदिने नमः वं अच्युताय नमः वों अकिलग्नाय नमः वं अनन्ताय नमः वं गिनाय नमः ॐ विश्वरूपाय नमः ॐ इज्जाय नमः ॐ ॐ इन्द्राय नमः ॐ ॐ नमः ॐ इन्दिरामन्दिरास्ताय नमः ओं वन्दनीयाय नमः ॐशाय नमः ॐ सुशीलाय नमः ॐ सुवक्षसे नमः ॐ वसुप्रदाय नमः ॐ वसवे नमः ॐ वासुदेवाय नमः ं उज्ज्वलाय नमः वों बुग्ररूपाय नमः वों उध्वगाय नमः वों विवस्वते नमः वों भुजत्किरणजालाय नमः वं हृषिकेशाय नमः वं पूज्यस्वलाय नमः वं वीराय नमः वों निर्जराय नमः जयाय नमः वों गूरुद्वयाभावयुक्तसारदये नमः वं ऋषिभञ्जाय नमः वों सुप्रसन्नाय नमः वों ऋगन्त्रे नमः वों रुक्षचक्रचराय नमः वों ऋजुस्वभावचित्ताय नमः वों नित्यस्तुत्याय नमः ॐकारमातृकावर्णरूपाय नमः वों उज्ज्वलतेजसे नमः वों रुक्षादिनादमित्राय नमः वों पुष्कराक्षाय नमः वों लुप्तदन्ताय नमः वों शान्ताय नमः वों कान्तिदाय नमः वों गणाय नमः वों कनक्कनकभूषाय नमः ॐ कज्योताय नमः वों लुनिताखिलदैत्याय नमः वं सत्यानन्दस्वरूपिणे नमः वं अपवर्गप्रदाय नमः वं आत्तशरण्याय नमः वं एकाकिने नमः वों भगवते नमः वुं सृष्टिस्थित्यन्तकारिणे नमः वों गुणात्मने नमः ॐ गृनिभृते नमः ॐ बृहते नमः ॐ ब्रह्मणे नमः ॐ ऐश्वर्यदाय नमः ॐ शर्वाय नमः ॐ हरिदस्वाय नमः ॐ सौरये नमः भों दशदिक्सम्प्रकाशाय नमः ॐ भक्तवस्याय नमः ॐ जस्कराय नमः ॐ जैने नमः वं जगदानन्दहेतवे नमः वों जन्ममृत्युजराव्याधिवर्जिताय नमः वो रदस्ताय नमः वं असुरारये नमः वं कमनीयकराय नमः वं अब्जवल्लभाय नमः वं अन्तर्बहिप्रकाशाय नमः वं अचिञ्चाय नमः ॐ आत्मरूपिणे नमः वं अच्युताय नमः वं अमरेशाय नमः वं परस्मै ज्योतिषे नमः वं अहस्कराय नमः वं रवये नमः वों हरये नमः वों परमात्मने नमः वो तरुणाय नमः वं वरेण्याय नमः वों ग्रहाणां पतये नमः ॐ भास्कराय नमः ॐ आदिमज्जान्तरहिताय नमः ॐ सौख्यप्रदाय नमः ॐ सकलजगतां पतये नमः ॐ सूर्याय नमः ॐ कपये नमः ॐ नारायणाय नमः ॐ परेशाय नमः ॐ तेजोरूपाय नमः ॐ श्रीं हिरण्यगर्भाय नमः ॐ ह्रीं सपङ्कराय नमः ॐ इष्टार्ददाय नमः ॐ अनुप्रसन्नाय नमः ॐ श्रीमते नमः ॐ श्रेयसे नमः वं भक्तकोटिसौच्यप्रदायिने नमः ॐ निखिलागमवेद्याय नमः ॐ नित्यानन्दाय नमः ो चाया उषा देवी समेत श्रीसूर्यनारायणस्वामिने नमः